नमो नमः। एकः भावः वर्तते, सविचारः भवन्तः चिन्तयन्तु। संसर्गजा दोषगुणाः भवन्ति। संसर्गेण सम्पर्केण यदि कुसम्पर्कः अस्ति, कुश्चितः जनः अस्ति, तदा कुविचारः समायाति। यदि सज्जनः अपि कुविचारेण ग्रस्तो भूत्वा रावणवत् यदि कुकार्यं करोति, तदा पश्चादेव मृत्युर्भवति। रामेण सज्जनेन भवति। अस्तु, कथनस्य आशयः कुकार्यस्य फलम् एव अपमानजनकं भवति। अस्माभिः कुविचारेण प्रभावितो भूत्वा कदापि कुकार्यं न करणीयं, तेन एव दोषः जायते। पुनश्च सद्गुणाः, यदा मित्रैः सह अस्माकं मिलनं भवति, तदा मित्रस्य ज्ञानेन वयम् अपि सुसंस्कृतः भविष्यामः। तत्र न दोषः। सन्मित्रेण सद्गुणाः, कुमित्रेण कुगुणाः। किन्तु एवं न मनुष्यः दुष्टः अस्ति। दुष्टस्य यदि चिन्तनं भवति, तदा दोषमुक्तः भवति मनुष्यस्त्रीवा। अतः मनुष्यः दोषमुक्तो भवेत्। एतदर्थं कुगुणान् एव दूरीकरणीयाः। कुगुणाः एव दूरीकरणीयाः। कुगुणाः एव अनर्थस्य कारणरूपाः। मनुष्यम् अपसंस्कृतं कुगुणाः एव कुर्वन्ति, कारयन्ति। अतः अस्माकं चिन्ताशक्ति तादृशी उत्तमा भवेत्, येन अस्माकं एव सद्विचारः भवेत्। सद्विचारेण सत्कार्यं भविष्यति। सत्कारेण अनन्तशान्तिः प्राप्स्यते इति। नमो नमः।